नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौवसाहुणम् वन्दितु सौवसिद्धे ध्रुवममलमणोवमं गदिं पत्ते वोचामि समयपाहुड मृणमो सुध केवली भणिदम्। पंच परमेष्टि भगवान की जय। देवादिदेव श्री 1008 ऋषभ देव भगवान की जय। परम पूज्य आचार्य प्रवर श्री नियमित परम पूज्य आचार्य गुरुवर श्री विद्यासागर जी महाराज की जय। परम पूज्य आचार्य प्रवर श्री समय सागर जी महाराज की जय। द्वादशांग जिनवाणी माता की जय। भाई साहब, आपने समय सारजी का मंगलाचरण बोला ना भाई साहब? हाँ जी, इसके आगे और इसका भी है, वो बोल दे हम। हाँ अवश्य। नमः समय साराय स्वानुभूत्या चकासते चित्त स्वभावाय भावाय सर्वभावांतरच्छिदे अनंत धर्मणस्तत्वं पश्यन्ति प्रत्यगात्मनः अनेकांतमयीर्मूर्तिर् नित्यमेव प्रकाशताम। सादर प्रणाम भाई साहब, सादर प्रणाम। शोभन। आचार्य महोदयाः स्वकीय दोहावली मध्ये लिखन्ति एकां दोहा छन्दः वयं पठामः अनन्तरं संस्कृतं वदामः। फूल राग का घर रहा कांटा रहा विराग तभी फूल का पतन हो राग त्याग तू जाग। पुष्पं यद् भवति तत् रागस्य गृहम् अस्ति। संसारे वयं पश्यामः सर्वेपि पुष्पं वाञ्छन्ति, कण्टकं न कोऽपि वाञ्छति। कण्टकं वैराग्यस्य सूचकं भवति, परन्तु अग्रे किं भवति, पतनं कस्य भवति, है ना? वृक्ष से गिरता कौन है? पुष्पं पतति, कण्टकं न पतति। हाँ? अतः भवान् अपि यदि पतनं न इच्छति तर्हि रागं त्यजतु वैराग्यं धारयतु, तेन भवान् उन्नतिं प्राप्स्यति, अवनतिं न प्राप्स्यति। सुंदरम उदाहरणम् आचार्य महोदयेन प्रस्तुतम् अस्ति। पुष्पे रागः भवति परन्तु पतनमपि पुष्पस्य भवति। एवमेव कण्टके रागः न भवति परन्तु सः तु कदापि भूमौ न पतति। अस्तु। इस पर मूक माटी में तो आचार्य श्री ने कितनी सारी एक्सप्लेनेशन दी है, फूल और कांटे के लिए कांटे को, और कांटे का कितना संवाद दिया है के साथ, कुंभकार के साथ। समीचीनं, शोभनम्। अस्तु, विगतकक्षायां वयं तत्र अद्य श्वः परश्वः प्रपरश्वः पुनः अद्य ह्यः परह्यः प्रपरह्यः इति विषये ज्ञातवन्तः। अहं गृहकार्यमपि दत्तवान्, तत् एका महोदया प्रेषितवती सम्भवतः, अहं तस्याः श्रुतवान्, अन्ये अपि प्रेषितवन्तः चेत् अहं न जानामि। पुनः एकां निवेदनं करोमि, इदानीम् उत्साहस्य हानिं मा कुर्वन्तु। सर्वेपि यथा आरम्भे उत्साहः भवति तथैव आत्मनि उत्साहं स्थापयन्तु, उत्साहपूर्वकं पठन्तु, तेन अस्माकं पाठने रुचिः भवति। अन्यान् अपि जनान् वयं योजयितुं शक्नुमः, कक्षायाः प्रचारं कर्तुं शक्नुमः, तेन अन्ये जनाः लाभान्विताः भविष्यन्ति चेत् अस्माकमपि लाभः भवति। अस्तु, यद्यपि भवन्तः जानन्ति एव अत्र किमपि शुल्कादिकं न स्वीक्रियते, तथा नास्ति लाभस्य अपेक्षा, परन्तु अधिकाधिकं जनाः भाषां जानन्तु, ग्रन्थान् पठन्तु इति मम तात्पर्यं वर्तते। अस्तु, चलामः, पश्यन्तु। भैया हमने भेजा था, आपने सुना है कि नहीं क्या मालूम? भेजा है मैंने। मैंने बोला ना कि एक व्यक्ति ने भेजा है, उन्होंने अच्छा बोला है। केवलम एकत्र तत्र त्रुटिः आसीत्, अन्यत्र नास्ति। भैया जी मैंने भी भेजा है। एवं, अभिलाषा महोदयायाः श्रुतवान् अहम्।
हाँ लक्ष्मी महोदय अनन्तरं प्रेषितवती स्यात् सायङ्काले मम हाँ, किं अभी भवति अभी थोड़ी देर पहले भेजा है अभी। मम विद्यालयः सायङ्कालीनः अस्ति। ओ, सार्धद्वादशवादनतः सार्धषट्वादनपर्यन्तम् अहं विद्यालये भवामि। तस्मिन् काले कदाचित् समयः मिलति चेत् शृणोमि, नो चेत् श्रोतुं न शक्नोमि। तदनन्तरं शीघ्रं ततः गृहम् आगन्तव्यं। गृहे आगत्य झटिति एव सज्जां कृत्वा बालाः भवन्ति, तैः सह समयः गच्छति। अनन्तरम् अत्र भवतां समक्षम् आगच्छामि। अस्तु, अस्ति इत्यस्य भूतकालं वयं ज्ञातवन्तः आसीत्। यथा अद्य बुधवासरः अस्ति, ह्यः मङ्गलवासरः आसीत्। अद्य तृतीया तिथिः अस्ति, ह्यः द्वितीया तिथिः आसीत्। अस्तु, अस्ति इत्यस्य आसीत् इति प्रयोगः भवति। आयन्तु इदानीं पश्यामः। यथा इतोपि वक्तुं शक्नुमः, आचार्य श्री विद्यासागर मुनिराजानां गुरुः आचार्य ज्ञानसागर गुरुः आसीत्। एवम् अनेके शब्दाः भवन्ति। पश्यामः, अग्रे चलामः। अधुना अस्ति, अधुना नाम वर्तमानकाले, पूर्वमिति पूर्वकाले। वृक्षः अस्ति, अंकुरः आसीत्। वृद्धः अस्ति, युवकः आसीत्। दरिद्रः अस्ति, धनिकः आसीत्। एवमेव पंडितः अस्ति, अधुना अधुना पंडितः अस्ति, सः पूर्वं मन्दः आसीत्। मन्दः इति अल्पबुद्धिः आसीत्। भैया जी, अधुना को इंग्लिश में अगर ट्रांसलेट करें तो नाउ बोलेंगे, NOW आम नाउ। आम नाउ नाउ है ना, पूर्वमिति अर्लियर। अस्तु, शान्तः अस्ति, क्रूरः आसीत्। कृशः अस्ति, पूर्वं स्थूलः आसीत्। एवं भवति। जनाः तत्र यदा स्थूलाः भवन्ति तदानीं विशिष्टं व्यायामं कुर्वन्ति। अद्यत्वे तु डैटिङ्ग् इति कुर्वन्ति, अथवा इतोपि विशिष्टाः तत्र योजनाः चलन्ति। अनेके जनाः तत्र किं नाम तत्र बॉडी शेप् परिवर्तनं कारयन्ति, तथा भवन्ति। अस्तु, इदानीं पश्यन्तु। अस्ति, एकः अस्ति। द्वौ चेत् वयं वदामः स्तः, बहवः चेत् सन्ति। वयं पूर्वं पठितवन्तः अस्ति, स्तः, सन्ति। एवमेव आसीत्, आस्ताम्। किं भविष्यति? आस्ताम्। पुनः बहुवचने आसन्। एकवारं सर्वे वदन्तु। आसीत्, आसीत्, आस्ताम्, आस्ताम्, आसन्। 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 अस्तु, पश्यामः। भाई साहब, अधुना यानी वर्तमान काल ना, अभी आम ऐसा। आम जी, अधुना, जी। सम्प्रति, इदानीम् इति बहवः शब्दाः सन्ति। तेषाम् अर्थः वर्तमानकाले भवति। वृद्धौ स्तः। अधुना वृद्धौ स्तः, पूर्वं बालकौ आस्ताम्। है ना, अभी वो दोनों व्यक्ति वृद्ध हैं, पहले वो दोनों बच्चे थे, बालक थे। एवं अधुना धनिकौ स्तः, पूर्वं कौ आस्ताम्? दरिद्रौ आस्ताम्। पूर्वं दरिद्रौ आस्ताम्। शोभनं। कः वदिष्यति अन्यत् अभ्यासं? सर्वेपि वक्तुमिच्छन्ति। अस्तु, सर्व उपरि नाम अत्र आगच्छति अभिलाषा महोदयायाः। सा वदति। जी, धनिको स्तः, दरिद्रो आस्ताम्। स्थूलो स्तः, कृशो आस्ताम्। क्रूरो स्तः, शान्तो आस्ताम्। और पढ़ना है। अस्तु, अग्रे वदति अत्र जयपुरतः शशि महोदया। क्रूरौ स्तः, शान्तौ आस्ताम्। दुर्जनौ स्तः, सज्जनौ आस्ताम्। सुन्दरौ स्तः, कुरूपौ आस्ताम्। एवं पूर्वं किम् आस्ताम् इति वयं ज्ञातवन्तः। आस्ताम् इति द्वाभ्यां कृते प्रयुक्तः भवति। अग्रे, अधुना
श्वेतकेशाः सन्ति, श्वेतकेशाः सफेद बाल इति। पूर्वं कृष्णकेशाः आसन्, आसन्ति, आसन्। एवम् अन्ये के जनाः हसन्ति। अत्र सर्वेषामपि आगमिष्यन्ति, चिन्ता मास्तु, न कोऽपि अत्र अवशिष्टः भवति। एषः तु किं नाम कर्मणः क्रमः अस्ति, कालेन सर्वम् आगच्छति। इदानीं दन्ताः न सन्ति, परन्तु पूर्वं दन्ताः आसन्, आसन्। अस्तु, इदानीं पश्यन्तु, फलानि पक्वानि सन्ति, पूर्वं कथम् आसन् इति वदति मनीषा मोदी महोदया वदति। पूर्वं फलानि अपक्वानि आसन्। आम्, अग्रे वदतु। पूर्वं नृपः आसन्। अधुना नायकाः सन्ति, अधुना नायकाः सन्ति। पूर्वं नृपः आसन्। आम्, वर्तमानकाले नायकाः, पश्यन्तु, नेतारः भवन्ति खलु। अस्माकं नरेन्द्र मोदी महोदयः सः नृपः नास्ति, परन्तु नायकः अस्ति। तर्हि अधुना नायकाः भवन्ति, पूर्वं नृपाः आसन्। पूर्वं काले नृपाणां शासनं भवति स्म, इदानीं तु नृपराज्यं नास्ति। अस्तु, राज्यव्यवस्था परिवर्तिता, लोकतन्त्रं वर्तते। अस्तु, अग्रे वदति लक्ष्मी महोदया वदति। जी भैया। अधुना यानानि सन्ति, पूर्वं षटकाः आसन्। अधुना राज्यानि 28 सन्ति, पूर्वं राज्यानि 25 आसन्। पूर्वं राज्यानि 25 आसन्। कोऽपि वक्तुं शक्नोति वा तानि त्रीणि नूतनानि राज्यानि कानि? जी भैया। पूर्वं 25 राज्यानि आसन्, अधुना 28 सन्ति। तर्हि नूतनराज्यानि कानि सन्ति? झारखण्डः अस्ति, छत्तीसगढ़ः अस्ति, पुनः उत्तराखण्डः अस्ति, उत्तराखण्डः अस्ति, इतोपि नूनं तेलङ्गाना अस्ति। तर्हि 29 स्यात्, परन्तु जम्मू कश्मीर इति राज्यस्य राज्यत्वं नष्टं, तत्तु केन्द्रशासित प्रदेशः जातः। अतः किं नाम तस्य 28 राज्यानि सन्ति, पुनः 8 केन्द्रशासित प्रदेशाः सन्ति। पूर्वं 7 आसन्, इदानीं 8 सन्ति। अस्तु, चलामः अग्रे। भैया जी, हम इसमें पूछ रहे थे कि जैसे ये है कि पहले ऐसे होते थे, अब ऐसे हैं, तो ये बहुवचन और एकवचन में कुछ चेंज होगा या कैसे? भवति खलु, एकवचने आसीत्, बहुवचने आसन्। अच्छा, एक वचन में तो आसीत है ना? हाँ जी। आसीत, युवकः आसीत्। द्विवचन में आस्ताम्, बहुवचन में आसन्। नहीं, जैसे हमें कहना कि पहले कोई काम ऐसे होता था, मतलब कुछ भी कि पहले वैसे पढ़ते थे बच्चे, और अब तो उसको पढ़ते थे, मतलब कुछ टेंस क्रिया का भी परिवर्तन होना, मतलब काल का। इसमें देखिए 2 चीजें हैं। एक तो हम क्रिया परिवर्तन करके बोल सकते हैं, पूर्वं छात्राः उषित्वा पठन्ति स्म। एक तो सॉरी, साक्षात क्रिया का प्रयोग करेंगे तो अपठन, अभी वो क्रियाएं आएंगी आगे। अभी तक हम लोगों ने 2 लकार पढ़े हैं, है ना? वर्तमान काल में पठति, पठतः, पठन्ति, पठसि, पठतः, पठथ, पठामि, पठावः, पठामः। इसी प्रकार आज्ञा के लिए हमने पठतु, पठताम, पठन्तु, पठ, पठतम, पठत, पठानि, पठाव, पठामः, ये पढ़े हैं। एवमेव भूतकालस्य क्रियापदानि आगमिष्यन्ति, आएंगे आगे चल के, धीरे धीरे अभ्यास में सब आएगा। भविष्यकाल के लिए भी आएंगे और विधिलिंग लकार में भी आएंगे। अस्तु, आहत्य संस्कृत भाषायां 10 लकाराः सन्ति। 10 लकार। हाँ, तो हम यही पूछना चाह रहे थे कि जैसे हम ये सेंटेंस है, मान लो कि आजकल हम किताबों से पढ़ते हैं और पूर्व में मतलब वैसे ताड़पत्र वगैरह पे पठन पाठन होता था, तो होता था के लिए क्या आएगा? इसका एक प्रयोग और होता है, इसमें स्म का प्रयोग कर लिया जाता है। स्म
जैसे इस्म। हाँ, अच्छा। आदा से और म स्म, वो जोड़ देंगे वर्तमान काल की क्रिया में, तो उससे वह क्रिया भूतकाल की बन जाएगी। उदाहरणं वदामि, अधुना छात्राः पुस्तकेन पठन्ति, जी पूर्वं जी छात्राः श्रुत्वा पठन्ति स्म। जी, यही पढ़ना पूछना चाह रहे थे, ये हाँ, समझ में। हाँ हाँ, ठीक। अहम, पठन्ति इस्म। हाँ, हाँ इदानीम् अहं द्विचक्रिका यानेन, किं नाम, मोटर् सैकिल् यानेन विद्यालयं गच्छामि। पूर्वम् अहं जी द्विचक्रिका यानेन विद्यालयं गच्छामि स्म, रिक्षा यानेन विद्यालयं गच्छामि स्म। एवं तर्हि जी स्म योजनीयं भवति। अधुना ठीक। अहं यानेन देवालयं गच्छामि, पूर्वम् अहं पद्भ्यां देवालयं गच्छामि स्म। जी अस्तु, ठीक। अधुना अहं लेखन्या लिखामि, लेखन्या लिखामि, पूर्वम् अहम् अङ्कन्या लिखामि स्म। एवं स्म इति भवति, स्म का उपयोग करने से भी बन जाता है, परंतु इदानीं क्रियापदमेव जानीमः। अस्तु, प्रथमपुरुषे वयं ज्ञातवन्तः आसीत्, आस्ताम्, आसन्। आसन। एकः युवकः आसीत्, युवकौ आस्ताम्, युवकाः आसन्। अस्तु, त्वम् असि इति इत्यस्य इदानीं जानीमः। पश्यन्तु, एकवारं सर्वे वदन्तु, आसीः, आस्तम्, आसम आस्त, आस्त आसीः, आस्तम्, आस्त। एकवारं षट् रूपाणि वदामि, वदन्तु, आसीत्, आस्ताम्, आसन्, आसीः, आस्ताम्, आस्तम्, आस्तम्, आस्त। पश्यामः। अधुना त्वं कुत्र कुत्र असि? त्वं यदा वदति अत्र उच्यते, त्वं नवमकक्षायाम् असि, पूर्वं त्वम् अष्टमकक्षायाम् आसीः। अधुना कुत्र असि? नवमकक्षायाम् असि, पूर्वम् अष्टमकक्षायाम् आसीः। एवम् अधुना त्वं चतुरः असि, पूर्वं त्वं मूर्खः आसीः। एवं प्रयोगं कुर्वन्तु। क्रमाङ्कं वदामि, इतः नाम वदामि। विलासमहोदय अद्य आगच्छति, श्वः ह्यः महोदयः न आगतवान्। जी भैया जी। आम्। त्वं चतुरः असि, अधुना त्वं चतुरः असि, पूर्वं त्वं मूर्खः आसीः। अधुना त्वं प्रवीणः असि, पूर्वं त्वं मन्दः आसि। इतोपि वदतु। अस्तु, अग्रे वदामि। नाम कः अस्ति अत्र? पारुल भगिनी। पारुल भगिनी वदतु। अधुना युवां स्वस्थो स्तः। न पूर्वम् अत्र एव तृतीयं चतुर्थं पञ्चमः च। ओके भैया जी। अधुना त्वं कृशः असि, पूर्वं त्वं स्थूलः आसीः। अधुना त्वं भारते असि, पूर्वं त्वं विदेशे आसीः। अधुना त्वं भारते असि, पूर्वं विदेशे आसीः। एवं त्वम् इति शब्देन सह मध्यमपुरुषे एकवचने, वर्तमानकाले तु असि, पुनः भूतकाले आसीः इति रूपं भवति। आयन्तु, इदानीं द्विवचनं जानीमः। लिख्यते अत्र, युवां स्वस्थौ स्तः। अधुना युवां स्वस्थौ स्तः, पूर्वं युवां रुग्णौ आस्तम्। अधुना युवां मूर्खौ स्तः, पूर्वं युवां पंडितौ आस्तम्। अस्तु, एवमेव अग्रे प्रयोगः करणीयः। अनीता महोदय। जी भैया जी। अधुना युवां सबलौ स्तः, पूर्वं युवां दुर्बलौ आस्तम्। अधुना युवां धीरौ स्तः,
पूर्वं युवां भीतौ आस्तम् अधुना युवां युवकौ स्तः पूर्वं युवां बालौ आस्तम् आस्तम शोभनम्। एवं अग्रे चलामः चेत् बहुवचने भवति यूयम् अध्यापकाः स्तः। अधुना यूयम् अध्यापकाः स्तः पूर्वं यूयं छात्राः आस्त। अधुना यूयं सरलाः स्तः पूर्वं उद्दण्डाः आस्त। एवमेव अग्रे वाक्यप्रयोगं करिष्यति विजया महाभागा। जी प्रणाम भाई साहब। प्रणमामि। अधुना यूयम् अध्यापकः स्तः पूर्वं यूयं छात्राः आस्त। अधुना यूयं सरलः स्तः पूर्वं यूयम् उद्दण्डाः आस्त। अधुना यूयम् आचार्याः स्तः पूर्वं यूयं शिक्षकाः आस्त। अधुना बोले भाई साहब। अन्यमपि अवसरं ददामि, अन्यस्मिन् वदामि। जी कोई बात नहीं भाई साहब। वदति कविता महोदया वदति। जय जगन्नाथ। जय जगन्नाथ। अधुना यूयं बालकः स्तः पूर्वं यूयं शिशवः आस्त। अधुना यूयं देहली नगरे स्तः पूर्वं यूयं वाराणसी नगरे आस्त। एवम् अत्र प्रयोगाः भवन्ति, पश्यन्तु। अग्रे चलामः। उत्तमपुरुषे क्रियापदप्रयोगं कुर्मः। वदन्तु एकवारं सर्वे। अत्र अशुद्धं लिखितम् अस्ति खलु? न क्षम्यताम्, अस्मि इत्यस्य आस्म। आसम् आस्व आस्म अहम् आसम् आवाम् आस्व वयम् आस्म। अवगमने आगच्छति। यथा नियमः जानन्ति एव सर्वे अपि। अधुना अहं वृद्धः अस्मि, पूर्वम् अहं तरुणः आसम्। अहम् इदानीं विशेषज्ञः अस्मि, पूर्वम् अहम् अल्पज्ञः आसम्। अधुना अहं शिक्षकः अस्मि, पूर्वम् अहं छात्रः आसम्। एवं प्रयोगं कुर्मः। द्विवचने आवां सुदृढौ स्वः पूर्वम् आवां शिथिलौ आस्व। अधुना आवां सैनिकौ स्वः पूर्वम् आवां कृषकौ आस्व इति। आस्व एवमेव बहुवचने आस्म इत्यस्य प्रयोगः क्रियते। एवं वक्तुं शक्यते। इदानीं वयं मनुष्यगतौ स्मः, पूर्वं वयं न जाने कस्यां गतौ आस्म। एवं वक्तुं शक्यते। अधुना अत्र अग्रे चलामि। भवन्तः तत्र लिखित पुस्तकानि प्राय येषां पार्श्वे सन्ति ते तु पूरयन्ति एव। निवेदनम् अस्ति, येषां पार्श्वे पुस्तकं गतवती प्राप्तं, ये पुस्तकं प्राप्तवन्तः ते कृपया तस्य प्रत्येकम् अभ्यासं पूरयन्तु। केवलम् एकमेकं न, अपि तु सर्वमपि अभ्यासं लिखन्तु। आरम्भतः लिखित्वा लेखनम् आरभताम्। अत्र आगच्छन्तु, है ना। शुरू से लिखना शुरू करें आप लोग और यहाँ तक पहुंचिए धीरे धीरे, तो उससे आपको और अभ्यास दृढ़ होगा। अहं 15 लिखितवती। शोभनं महोदय, भवती तथा करोति। यद्यपि भवतीनामपि बहु समयः अमूल्यः भवति, तथापि विशिष्टं कृतवती। अस्तु, अत्र मिश्रिताभ्यासः वर्तते। आसीत् एकवारं वदन्तु। आसीत् आस्ताम् आसन् आसीः आस्तम् आस्त आसम् आस्व आस्म। पश्यन्तु, अत्र वाक्यप्रयोगं वर्तते। अधुना वृक्षः अस्ति, पूर्वं किम् आसीत्? अंकुरः आसीत्। तर्हि एकस्य एकेन योजनं कर्तव्यम्। एक नंबर का जोड़ी मिलाना भैया जी, जोड़ी मिलाना। जोड़ी मिला करके और इनमें से कोई एक शब्द का प्रयोग करना है। यथा वृक्षः पूर्वम् अंकुरः आसीत्। भवती महिला पूर्वं बालिका
पूर्वम् अत्र बालिका विद्या पूर्वं बालिका बालिका आसीत् आसीत् हाँ? एवमेव भवनं पूर्वं कुटीरम् आसीत् अस्तु एवं त्रयोदश वाक्यानि तत्र प्रयोक्तव्यानि अद्य एतावत्पर्यन्तं वयं पठामः किञ्चित् संवादं कुर्मः अत्रैव अहं पाठनं विरमामि पाठनात् विरमामि अग्रे च प्रवर्ते संवादं कः कर्तुम् इच्छति यः पूर्वं न कृतवान् एकवारमपि संस्कृतभाषणं न कृतवान् कः अस्ति तादृशः इदानीं भैया जी मैंने हमने नहीं नहीं किया। किया, अभिलाषा महोदय न कृतवती अस्तु हमने भी अस्तु नहीं अद्य किया। अभिलाषा महोदय वदति श्वः पञ्जाब प्रान्तं गमिष्यामः अद्य गुर्जर प्रान्तम् इति गुजरात देशं चलामः श्वः अनिता महोदयाम् अवसरं दास्यामः आयन्तु जयतु जिनेन्द्रः महोदये जयन्तु जयतु जिनेन्द्र। जिनेन्द्र। भवती स्वस्था वा आम् अहं स्वस्था अस्मि। अहं स्वस्था अस्मि सर्वं तत् गृहे सर्वं कुशलम् अस्ति खलु सर्वे कुशलम्। एवम् एवं शोभनं शोभनम् अस्तु तथैव स्यात् भवती अहमदाबाद नगरे निवसति इति वयं श्रुतवन्तः पूर्वं वदतु तत्र भवती पूर्वं संस्कृतं पठितवती वा आम् आम् पूर्वं संस्कृतं पठितवती। कुत्र विद्यालये महाविद्यालये अथवा इतोपि अग्रे बालकस्य पुस्तकानि बालकपुस्तके एवं भवती बाल्यकाले संस्कृतं न अधीतवती पठितवती। एवं तत्र संस्कृतं चलति वा अथवा गुजराती चलति भैया जी आम क्या हिंदीं वदतु नास्ति चिंता यदि न आगच्छति अहं वदिष्यामि मैं तो भैया जी मध्य प्रदेश से पढ़ाई की है एवं और यहाँ पर आफ्टर मैरिज आए हैं। एवम् अनन्तरम् आगच्छति अस्तु भवती मध्यप्रदेशतः अस्ति मूलं हाँ। मध्यप्रदेशे भवती संस्कृतं ज्ञातवती अस्तु वयं तु चिन्तयामः इदानीं गुजराती भाषामपि ज्ञास्यामः इति अहं गुजराती भाषा वदामि वदति वदति शोभनं गुजराती सरलमस्ति अधिकं कठिनं नास्ति एकवारम् अहमपि तत्र सुधासागर मुनिराजानां चातुर्मासः अभवत् सूरत् नगरे तदानीं तत्र शिबिरे गतवान् इतः 20 वर्षेभ्यः पूर्वम् अद्य 20 वर्षाणि जातानि तदानीम् अहं तत्र इष्टोपदेशग्रन्थं मुनिराजमुखात् पठितवान् तत्र पार्ले पॉइंट इति अस्ति तत्र सूरत् नगरे तस्मिन् जिनालये अहम् अधीतवान् पुनः महुवा नगरम् अस्ति ग्रामः वर्तते तत्र बहु सुन्दरं जिनालयम् अस्ति नदी तटे वर्तते बहु सुन्दरं जिनबिम्बम् अस्ति भगवतो पार्श्वनाथस्य भवती तत्र गतवती वा आम् महुवा नगरं दृष्टवती शोभनं शोभनं तत्र बहु सुन्दरं किं नाम अस्माकं भगवतः प्रतिमा अस्ति मम तु पुनः पुनः दर्शनस्य इच्छा भवति परन्तु भवन्तः जानन्ति एव द्वितीय आश्रमे बहवः सङ्कटाः भवन्ति न कोऽपि कर्तुम् इच्छति शक्नोति यथा इच्छति अस्तु इतोपि वदतु अहमेव वदामि भवतीम् अवसरमेव न ददामि भवती संस्कृतं बालकपुस्तके बाल्यकाले पठितवती भवती पूर्वं संस्कृतं वदति स्म वा न अहं संस्कृतं न वदति न वदामि प्रथमवारम् एव संस्कृतं वदति प्रथमवारं संस्कृतं वदामि शोभनम् एतत् तथापि साफल्यमस्ति यत् अल्पे एव काले भवती संस्कृतम् एवं मनोयोगपूर्वकं वदति पठति च इति शोभनमस्ति पुनः भवती संस्कृतं किमर्थं पठति इच्छा है वक्तुम् इच्छामि पठितुम् इच्छा अस्ति वक्तुम् इच्छामि और जो अपने ग्रंथ है संस्कृत में है तो उनको समझ सके इसके लिए भी शोभनं शोभनं पवित्रम् उद्देश्यम् अस्ति इतोपि किं नाम तत्र संस्कृतपठनेन बहवः लाभाः भवन्ति भवती किमपि लाभम् अनुभवति वा संस्कृतपठनेन बुद्धेः विकासः भवति अस्माकं ध्यानं केन्द्रितं भवति
इति बहु अस्य वैशिष्ट्यम् अस्ति अस्याः भाषायाः यथा अहम् अनुभवं करोमि। अस्तु, समयः अधिकः जायते, अतः एतावत्पर्यन्तमेव संवादं करोमि। सर्वे कुशलिनः भवन्तु, सर्वे सुखिनः भवन्तु इति सर्वेभ्यः अहं जयतु जिनेन्द्रः इति वदामि। जय जिनेन्द्र भैया जी। इदानीं अहं वंदना दीदी जी। वंदना दीदी जी। दीदी वंदना। जय जिनेन्द्र। जय जिनेन्द्र दीदी वंदना। जय जिनेन्द्र भैया जी। अहं ग्रन्थं वंदना जी। स्थापयामि। आदरणीय महोदय वंदना दीदी। रिकॉर्डिंग